ॐ आतून इन्द्रक्षुमन्तम् चित्रम् ग्राभम् सङ्गृभाय महाहस्तेन दक्षिणेन विद्माहित्वा तु विकूर्मिन्तु विदेष्णम् तु विमघम् तु विमात्रमवोभिः न हित्वा शूरदेवानमर्ता सोदित्सन्तम् भीमन्नगाम् वारयन्ते। एतोऽन्विन्द्रम् स्तवामेशानम् वस्वस्वराजम् नराधसामर्धिषन्नः प्रस्तोषदुपगासिषच्छ्रवत्सामगीयमानम् अभिराधसा जुगुरत्। आनो भरदक्षिणेनाभिसव्येन प्रमृश इन्द्रमानो वसोर्निर्भाग उपक्रमस्वाभरधृषता धृष्णो जना।